శ్రీ గురుభ్యో నమః. హరి ఓం. శ్రీ గణేశాయ నమః. శ్రీమాత్రే నమః. ఓం ఈకార రూపిణ్యై నమః. ஸ்ரீமத்தேவி பாகவத மகாபுராண மூல பாராயணம் ஸ்கந்தம் 5 அத்தியாயம் 24. தூதுவர் உரை. சண்டி எனப்படும் ओम नमः चण्डिकायै. व्यासोवाच देव्यास्तद्वचनं स दूतप्राह विस्मितः किं प्रूषे रुचिरापाङ्गी स्त्री स्वभावात्ति साहसात् इन्द्राद्या निर्जिता येन देवदैता तथा परितं कथं समरे देवी चेतुमिच्छसि भामिनि त्रैलोक्ये तादृशो नास्ति यः शुम्भं समरे जयेत् का त्वं कमलपत्राक्षि तस्याग्रे युधि साम्प्रतम् अविचार्य न वक्तव्यं वचनं क्वापि सुन्दरी फलं स्वपरयो ज्ञात्वा वक्तव्यं समयोचितम्. त्रैलोक्याधिपति शुम्भः तव रूपेण मोहितः त्वाञ्च प्रार्थयते राजा कुरु तस्येप्सितं प्रिये त्यक्त्वा मूर्खस्वभावं त्वं सम्मान्य वचनं मम भज शुम्भं निशुम्भं वाहितमेतद्ब्रवीमि ते शृङ्गारः सर्वथा सर्वैः प्राणिभिः परया मुदा सेवनीयो बुद्धिमद्भिः न वानामुत्तमो यतः नागमिष्यसि चेत्पाले संक्रुद्धपृथिवीपतिः अन्यानाज्ञाकरान् प्रेष्य फलान्नेष्यति साम्प्रतं केशेष्वाकृष्यते नूनं दानवा फलदर्पिताः न त्वां न ईष्यन्ति वामोरु तरसा शुम्भसन्निधौ स्वलज्जां रक्षतन्वङ्गी साहसं क्व युद्धं निशितैः बाणैः क्व शुकं रतिसङ्कजं सारासारं परिच्छेद्य कुरु मे वचनं पटु भज शुम्भं निशुम्भं वा लब्धासि परमं शुकं. देव्युवाच सत्यं दूतमहाभाग प्रवक्तुं निपुणे ह्यसि निशुम्भशुम्भौ जानामि फलवन्ता विधिध्रुवं प्रतिज्ञा मे कृता बाल्यः अतन्यथा सा कथं भवेत् तस्मात् ब्रूहि निशुम्भं च शुम्भं वा बलवत्तरं विना युद्धं न मे भर्ता भविता कोऽपि जित्वा मां तरसा कामं करं गृह्णातु साम्प्रतं यत् युद्धेच्छय समायातां विद्धि माम बलां नृप युद्धं देहि समर्थोऽसि वीरधर्मं समाचर बिभेषि मम शूर त्रिदिवं च धरां त्यक्त्वा जीविते चायतस्थिते इति दूतवदाशु त्वं गत्वा स्वपतिमादरात् स विचार्य यथा युक्तं करिष्यति महाबलः संसारे दूतधर्मोऽयं यत् सत्यं भाषणं किल सौत्रपद्यौ च धर्मज्ञ तथा त्वं कुरु माचिरं. व्यासोवाच तद्वचनं श्रुत्वा नीतिमद्बलसंयुतं हेतुयुक्तं प्रकल्पं च विस्मितप्रययौ तदा गत्वा दैत्यपतिं दूतोन्विचार्य च पुनः पुनः प्रणम्य पादयो बृह्वः प्रत्युवाच नृपं च तं राजनीतिकरं वाक्यं मृदुपूर्वं प्रियं वचः दूतोवाच सत्यं प्रियं च वक्तव्यं तेन चिन्ता परो अप्रियं वदतां कामं राजा कुप्यति सर्वथा साक्षात् कुत समायातः कस्य वा किं बला न ज्ञानगोचरं किञ्चित् किब्रवीमि विचेष्टितं युद्धकामा मया दृष्टा गर्विता कटुभाषिणी तया यत् कथितं सम्यक् तच्छृणुष्व महामते मया बाल्यात् प्रतिज्ञेयं कृता पूर्वं विनोदतः सखीनां पुरतः कामं विवाहं प्रति सर्वथा यो मां युद्धे जये दत्ता दर्पञ्च विदुनोति वै तं वरिष्याम्यहं कामं पतिं समबलं किल न मे प्रतिज्ञामित्यासा कर्तव्या नृपसत्तम तस्मात् युध्यस्व धर्मज्ञ जित्वा मां स्ववशं कुरु तयेति
यथेच्छसि महाराज तथा कुरु तव प्रियं सायुधार्थं कृतमतिः सायुधा सिंहकामिनी निश्चला वर्तते भूप यद्योग्यं तद्विधीयतां व्यासोवाच इत्याकर्ण्य वचस्तस्य सुग्रीवस्य नराधिपः पपृच्छ भ्रातरं शूरं समीपस्थं महाबलं शुम्भोवाच भ्रातः किमत्र कर्तव्यं ब्रूहि सत्यं महामते नार्येका योद्धुकामास्ति समाह्वयति साम्प्रतम् अहं गच्छामि संग्रामे त्वं वा गच्छ फलान्वितः यद्रोचते निशुम्भात्र तत्कर्तव्यं मया किल निशुम्भोवाच न मया न त्वया वीर गन्तव्यं रणमूर्धनि प्रेषयस्व महाराज आगमिष्यति शुम्भत्र विवाह संविधीयतां व्यासोवाच तन्निशम्य वचस्तस्य शुम्भो भ्रातुः कनीयसः कोपात् सम्प्रेषयामास पार्श्वस्थं धूम्रलोचनं शुम्भोवाच धूम्रलोचन गच्छाशु सैन्येन महता वृतः गृहीत्वा नयतां मुक्तां स्ववीर्यमदमोहितां देवो वा दानवो वापि मनुष्यो वा महाबलः तत्पार्श्वनिग्राहतां प्राप्तो हन्तव्यस्तरसा त्वया तत्पार्श्ववर्तिनीं कालीं हत्वा संगृह्यतां पुनः शीघ्रमत्र समागच्छ कृत्वा कार्यमनुत्तमं रक्षणीया त्वया साध्वी मुञ्चन्दी मृतमार्गणान् यत्रेण महता वीर मृतदेहा कृशो सर्वथा सा न हन्तव्या रक्षणीया प्रयत्नतः व्यासोवाच इत्यातिष्ठत् तथा राज्ञा तरसा धूम्रलोचनः प्रणम्य शुम्भां सैन्येन वृतशीघ्रं ययौ रणे असाधूनां सहस्राणां षष्ट्या तेषां वृतस्तथा स ददर्श ततो देवीं रम्योपवनसंस्थितां दृष्ट्वा तां मृगौषावाक्षीं विनयेन समन्वितः उवाच वचनं श्लक्ष्णं हेतुमद्रासभूषितं शृणुदेवी महाभागे शुम्भस्त्वद्विरहातुरः दूतं प्रेषितवान् पार्श्वे तव नीतिविशारदः रसपङ्के भयोद्विग्नः सामपूर्वं त्वयि स्वयं तेनागत्य वच प्रोक्तं विपरीतं वरानने वच बभूव रसमार्गज्ञे शुम्भकामविमोहितः दूतेन तेन न ज्ञातं हेतुगर्भं वचस्तव यो मां जयति संग्रामे यदुक्तं कठिनं वच न ज्ञातस्तेन संग्रामे द्विविध खलु मानिनी रतिजोतोत्साहश्च पात्रभेदे विवक्षितः रति च त्वयि वामोरु शत्रुरुत्साहजः स्मृतः सुखतप्रथमकान्ते दुःखदश चारिज स्मृतः जानाम्यहं वरारोहे भवत्या मानसं किल रतिसङ्ग्रामभावस्ते हृदये परिवर्तते इति तज्जं विदित्वा मां त्वत्सकाशं नराधिपः प्रेषयामास सम्बोध्य भज शुम्भं त्रिलोकेशं देवतर्पणं पट्टराज्ञे प्रिया भूत्वा भुङ्क्ष्व भोगाननुत्तमान् जेष्यति त्वां महाबाहुः शुम्भकामफलार्थवित् विचित्रान् कुरु भावां स्वं सोऽपि भावान् करिष्यति भविष्यति कालिकेयं तत्र वै नर्मसाक्षिणि एवं शङ्करयोगेन पतिर्मे परमार्थवित् जित्वा त्वां सुखशय्यायां परिश्रान्तं करिष्यति रक्तदेहं नगाथैः दन्तैश्च कण्डिताधरां श्वेतक्लिन्नां प्रपग्नां त्वां संवितास्यति भूपतिः भविता मानसः कामो रतिसङ्ग्रामजस्तव दर्शनात् त्वज एव भज शुम्भं गणात्यक्षं मानने याति मानिनी मन्दभाग्याश्च ते नूनं ह्यस्त्रयुद्धप्रिया च येन ददर्हास्य कान्ते त्वं सदा सुरतवल्लभे अशोकं कुरु राजानं पादाघातविकासितं फकुलं शीतुशेकेन तथा कुरपकं गुरु ॐ श्री इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रयां संहितायां पंचमस्कन्धे देवी महात्म्ये देवी पार्श्वे धूम्रलोचन दूत प्रेषणं नाम चतुर्विंशोऽध्यायः।